ॐ श्री राधायै नमः। अथ श्री राधा अष्टकम्। नमस्ते श्रियै राधिकायै परायै, नमस्ते नमस्ते मुकुन्द प्रियायै, सदानन्दरूपे प्रसीद त्वमन्तः प्रकाशे स्फुरन्ति मुकुन्देन सार्धं प्रकाशे स्फुरन्ति मुकुन्देन सार्धं। स्ववासोपहारं यशोदासुतं वा स्वदध्यादिचौरं समाराधयन्तीं स्वदाम्नोदरं या बबन्धाशु नीव्या प्रपद्येनु दामोदरप्रेयसीं तां प्रपद्येनु दामोदरप्रेयसीं ताम्। दुराराध्यमाराध्य कृष्णं वशे त्वं महाप्रेमपूरेण राधाभिधा भूः। स्वयं नामकृत्य हरिप्रेम यच्छ प्रपन्नाय मे कृष्णरूपे समक्षं प्रपन्नाय मे कृष्णरूपे समक्षम्। मुकुन्दस्त्वया प्रेम दोरेण बद्धः पतङ्गो यथा त्वामनुभ्राम्यमानः उपक्रीडयन् हार्दमेवानुगच्छन् कृपावर्तते कारयातो मयेष्टिं कृपावर्तते कारयातो मयेष्टिम्। व्रजन्तीं स्ववृन्दावने नित्यकालं मुकुन्देन साकं विधायाङ्कमालं सदा मोक्षमानानुकम्पाकटाक्षैः श्रियं चिन्तयेत् सच्चिदानन्दरूपां श्रियं चिन्तयेत् सच्चिदानन्दरूपाम्। मुकुन्दानुरागेन रोमाञ्चिताङ्गीम् अहं व्याप्यमानां तनुस्वेदबिन्दुं महाहार्दवृष्ट्या कृपापाङ्गदृष्ट्या समालोकयन्तीं कदा त्वां विचक्षे समालोकयन्तीं कदा त्वां विचक्षे। पदाङ्कावलोके महालालसौघं मुकुन्दः करोति स्वयं ध्येयपादः पदं राधिके ते सदा दर्शयान्तः हृदितो नमन्तं किरद्रोचिषं मां हृदितो नमन्तं किरद्रोचिषं माम्। सदा राधिका नाम जिह्वाग्रतः स्यात् सदा राधिका रूपमक्ष्यग्र आस्तां श्रुतौ राधिका कीर्तिरन्त स्वभावे गुणाराधिकायाः श्रिया एतदीहे गुणाराधिकायाः श्रिया एतदीहे। इदं त्वष्टकं राधिकायाः प्रियायाः पठेयुः सदैवं हि दामोदरस्य सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखीमूर्तयो युग्म सेवानुकूलाः सखीमूर्तयो युग्म सेवानुकूलाः। इति श्री भगवन् निम्बार्क महामुनीन्द्र विरचितं श्री राधा अष्टकं सम्पूर्णम्।